just keep it there. If anybody wants, they will come and take it. Today we will chant the first the dhyana mantras and then Ratri Suktam followed by chapters 4 to 8. Sri Gurubhyo Namaha Harihi Om. बन्धुककुसुमाभासां पञ्चमुण्डाधिवासिनीं स्फुरच्चन्द्रकलारत्न मुकुटां मुण्डमालिनीं त्रिनेत्रां रक्तवसनां पीनोन्नतघटस्तनीं पुस्तकं चाक्षमालां च वरं चाभयकं क्रमात् ददतीं संस्मरे नित्यम् उत्तरां नायमानितां या चण्डी मधुकैटभादिदैत्यदलनी या माहिषोन्मूलिनी या धूम्रेक्षणचण्डमुण्डमथनी या रक्तबीजाशनी शक्तिशुम्भनिशुम्भदैत्यदलनी या सिद्धिदात्री परा सा देवी नवकोटिमूर्तिसहिता मां पातु विश्वेश्वरी. अत श्रीरात्रिसूक्तम्. ॐ रात्रिव्यक्यदायति पुरुत्रा देवी अक्षभिः विश्वा अधिश्रियो ओधित ओर्वप्रा अमर्त्या निवतो देवी उद्वतः ज्योतिषाबाधते तमः निरुस्वसारमस्कृतोषसं देव्यायति अपेदुहासते तमः सानो अद्ययस्या वयन्नितेयामन्न विक्ष्महि वृक्षेण वसतिं वयः निग्रामासो अविक्षत निपद्वन्तो निपक्षिणः निश्येनासश्चिदर्थिनः यावया वृक्ष
यवयस्ते नमोर्मे अथानसुतरा भव उपमापेपि शत्तमः कृष्णं व्यक्तमस्थित उषर्णे वयातय उपते गायिवाकरं वृणीष्व दुहितर्दिवः रात्रिस्थो मन्न जिज्ञुषे। ओम शांति शांति शांति। अथ चतुर्थोऽध्यायः ध्यानम्। कालाभ्राभां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शंखं चक्रं कृपाणं त्रिशिकमपि करैर् उद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्याये दुर्गां जयाख्यां त्रिदशगणवृतां सेवितां सिद्धिकामैः। अथ चतुर्थोऽध्यायः। ऋषिरुवाच शक्रादयः सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तुष्टुवुः प्रणतिनं रशिरोदरांसा वाग्भिप्रहर्षपुलकोद्गमचारुदेहा देव्यायया ततमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्यां भक्त्या नतास्म विदधातु शुभानि सानः यस्याः प्रभावमतुलं भगवाननन्तो ब्रह्माहरश्च न हि वक्तुमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभभयस्य मतिं करोतु या श्री स्वयं सुकृतिनां भवनेश्वलक्ष्मी पापात्मनां कृतधियां हृदयेषु बुद्धि श्रद्धा सतां कुलजनप्रभवस्य लज्जा तां त्वां नतास्म परिपालय देवि विश्वम् किं वर्णयाम तव रूपमचिन्त्यमेतत् किं चातिवीर्यमसुरक्षयकारि भूरि किं चाहवेषु चरितानि तवाति यानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतुः समस्तजगतां त्रिगुणापि दोषैर् न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूतम् अव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्या समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाहा शिवै पितृगणस्य च तृप्तिहेतु उच्चार्यसे त्वमत एव जनैस्वधा च या मुक्तिहेतुरविचिन्त्य महाव्रता त्वम् अभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैर् विद्यासि सा भगवती परमा हि देवी शब्दात्मिकासु विमलर्घ्यजुषां निदानम् उद्गीतरम्यपदपाठवतां च साम्नाम्
देवी त्रयी भगवती भवभावनाय वार्ता च सर्व जगतां परमार्तिहंत्री मेधासि देवि विदिताखिल शास्त्र सारा दुर्गासि दुर्ग भव सागर नौरसंगा श्री कैटभारि हृदयैक कृताधिवासा गौरी त्वमेव शशि मौलि कृत प्रतिष्ठा ईषत्सहासममलं परिपूर्णचंद्र बिंबानुकारि कनकोत्तम कांतिकांतम् अत्यद्भुतं प्रहृतमाप्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवि कुपितं भ्रुकुटीकरालम् उद्यच्छ शाङ्कसदृशच्च वियन्न सद्य प्राणान् मुमोच महिषस्तदतीव चित्रम् कैर्जीव्यते हि कुपितान्तकदर्शनेन देवि प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि विज्ञातमेतदधुनैव यदस्तमेतन् नीतं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां तेषां यशांसि न च सीदति धर्मवर्ग धन्यास्तयेव निवृतात्मज भृत्यधारा येषां सदाभ्युदयदा भवती प्रसन्ना धर्म्याणि देवि सकलानि सदैव कर्माणि अत्यादृतः प्रतिदिनं सुकृती करोति स्वर्गं प्रयाति च ततो भवति प्रसादात् लोकत्रयेऽपि फलदा ननु देवि तेन दुर्गे स्मृता हरसि भीतिमशेषजन्तो स्वस्थै स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता येभिर्हतैर्जगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापम् संग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवी दृष्ट्वैव किं न भवती प्रकरोति भस्म सर्वासुरा नरिषु यत्प्रहिणोषि शस्त्रम् लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रभूता इत्थं मतिर्भवति तेष्वपि तेति साध्वी खड्गप्रभानिकरविस्फुरणैस्ततोऽग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणां यन्नागता विलयमंशुमदिन्दुखण्ड योग्याननं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतदविचिन्त्यमतुल्यमन्यैः वीर्यञ्च हन्तृतदेव पराक्रमाणां वैरिष्वपि प्रकटितैव दया त्वयेत्थम् केनोपमा भवतु तेऽस्य पराक्रमस्य रूपञ्च शत्रुभयकार्यतिहारि कुत्र चित्ते कृपासमरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीता दिवं रिपुगणाभयमप्यपास्तम् अस्माकमुन्मदसुरारिभवं नमस्ते शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्यानि स्वनेन च
प्राच्याम रक्ष प्रतीच्याम च चंडिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य चोत्तरस्याम तथेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यन्त घोराणि तैरक्षास्मांस्तथा भुवम् खड्गशूल गदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लव संगीनि तैरस्मान् रक्ष सर्वतः ऋषिरुवाच एवं स्तुता सुरैर्दिव्यै कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैः सुधूपिता प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान् देव्युवाच म्रियतां त्रिदशाः सर्वे यदस्मत्तोऽभिवाञ्छितम् ददाम्यहमतिप्रीत्यास्तवैरेभिः सुपूजिता देवावूचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयं निहतः शत्रुरस्माकं महिषासुरः यदि चापि वरो देयस्त्वयास्माकं महेश्वरी संस्मृता संस्मृता त्वं नो हिंसेताः परमापदः यस्य मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने तस्य वित्तर्भिर्भवैर्धनदारादिसम्पदां वृद्धये स्मत्प्रसन्ना त्वं भवेताः सर्वदाम्बिके ऋषिर्वाच इति प्रसादिता देवैर्जगतोऽर्ते तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप इत्येतत् कथितं भूप सम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी पुनश्च गौरी देहासा समुद्भूता यथा भवत् वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयो रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये शक्रादिस्तुतिर्नाम चतुर्थोऽध्यायः अथ उत्तमचरितम् ॐ नमश्चण्डिकायै ध्यानम् घण्टाशूलहलानि शङ्खमुसले चक्रं धनुःसायकम् हस्ताब्जैर्दधतीं घनान्तविलसच्छीतां श्रुतुल्यप्रभाम् गौरीदेहसमुद्भतां भवां त्रिजगताम् आधारभूतां महा पूर्वामत्र सरस्वतीं मनुभजे शुम्भादिदैत्यार्दिनीम् अथ पञ्चमोऽध्यायः ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्याम् असुराभ्याम् शचीपतेः त्रैलोक्यं यज्ञभागाश्च रथामलमदबलाश्रयात् तावेव सूर्यतां तद्वद् अधिकारं तथैन्दवम् कौबेरमथयाम्यं च चक्राते वरुणस्य च तावेव पवनर्धिं च चक्रतुर्वह्नि कर्म च ततो देवा विनिर्धूता भ्रष्टराज्या पराजिता कृताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्यपराजिताम् तयास्माकं वरो दत्तो यथापत्सुस्मृता किला भवतां नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवाहिमवन्तं नगेश्वरम्
जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुवुः देवाऊचुः ओम ऐं नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियता प्रणतास्मतां रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतावृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैरृत्यै भूभृतां लक्ष्म्यै शर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता
नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः। चितिरूपेण या कृत्स्नं एतद्व्याप्य स्थिता जगत्। नमस्तस्यै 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 नमो नमः। स्तुता सुरैः पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता। करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः। या साम्प्रतं चोद्धतदैत्यतापितैरस्माभिरीशा च सुरैर्नमस्यते। या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः। ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययौतो ये जाह्नव्या नृपनन्दन। साब्रवीत्तान् सुरान् शुभ्रूर्भवद्भिस्तूयतेऽत्र का। शरीरकोटतश्चास्याः समुद्भूता ब्रवीच्छिवा। स्तोत्रं ममैतत्क्रियते शुम्भदैत्यनिराकृतैः। देवैः समेतैः समरे निशुम्भेन पराजितैः। शरीरकोशाद्यत्तस्याः पार्वत्या निःसृताम्बिका। कौशिकीति समस्तेषु ततो लोकेषु गीयते। तस्यां विनिर्गतायां तु कृष्णा भूत्सापि पार्वती। कालिकेति समाख्याता हिमाचलकृताश्रया। ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं। ददर्श चण्डो मुण्डश्च भृत्यौ शुम्भनिशुम्भयोः। ताभ्यां शुम्भाय चाख्याता सातीव सुमनोहरा। काप्यास्ते श्रीमहाराज भासयन्ती हिमाचलम्। नैव तादृक् क्वचिद्रूपं दृष्टं केनचिदुत्तमम्। ज्ञायतां काप्यसौ देवी गृह्यतां चासुरेश्वर। स्त्रीरत्नमतिचार्वङ्गी द्योतयन्ती दिशस्त्विषा। सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति। यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो। त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे। ऐरावतः समानीतो गजरत्नं पुरन्दरात्। पारिजाततरुश्चायं तथैवोच्चैश्रवाहयः। विमानं हंससंयुक्तं एतत्तिष्ठति तेऽङ्गणे। रत्नभूतमिहानीतं यदासीद्वेदसोद्भुतम्। निधिरेशमहापद्मः समानीतो धनेश्वरात्। किञ्जल्किनीं ददौ चाब्धिर्मालामम्लानपङ्कजाम्। छत्रं ते वारुणं गेहे काञ्चनस्यावितृष्टति। तथायं स्यन्दनवरो यः पुरासीत् प्रजापतेः। मृत्योरुत्क्रान्तिदानामशक्तिरीशत्वया हृता। पाशः सलिलराजस्य भ्रातुस्तव परिग्रहे। निशुम्भस्याब्धिजाताश्च समस्ता रत्नजातयः।
वह्निश्चापि दधौ तुभ्यमग्निशौचे च वाससी। एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते, स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते। ऋषिर्वाच निशम्येति वचः स्तुम्भः स तदा चण्डमुण्डयोः। प्रेषयामास सुग्रीवं दूतं देव्या महासुरम्। इति चेति च वक्तव्या सागत्वा वचनान् मम, यथा चाभ्येति सम्प्रीत्या तथा कार्यं त्वया लघु। स तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने, सा देवी तां ततः प्राह श्लक्ष्ण्यं मधुरया गिरा। दूत उवाच देवी दैत्येश्वरः शुम्भस्त्रैलोक्ये परमेश्वरः, दूतोऽहं प्रेषितस्तेन तत्सकाशमिहागतः। अव्याहताग्न्यः सर्वासु यः सदा देवयोनिषु, निर्जिता किल दैत्यारिस्तदस यदाह शृणुष्वतत्। मम त्रैलोक्यमखिलं मम देवावशानुगाः, यज्ञभागानहं सर्वानुपश्नामि पृथक् पृथक्। त्रैलोक्ये वररत्नानि मम वश्यान्यशेषतः, तथैव गजरत्नं च ऋतं देवेन्द्रवाहनम्। क्षीरोदमथनोद्भूतमश्वरत्नं ममामरै, उच्चैश्रवससंज्ञं तत्प्रणिपत्य समर्पितम्। यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च, रत्नभूतानि भूतानि तानि मय्येव शोभने। स्त्रीरत्नभूतां त्वां देवी लोके मन्यामहे वयम्। सा त्वमस्मानुपागच्छ यत्तो रत्नभुजो वयम्। मां वा ममानुजं वापि निशुम्भमुरुविक्रमम्, भज त्वं चञ्चलापाङ्गी रत्नभूतासि वह्यतः। परमैश्वर्यमतुलं प्राप्स्यते मत्परिग्रहात्। एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज। ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगौ। दुर्गा भगवती भद्रायेदं धार्यते जगत्। देव्युवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोदितम्। त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः, किं त्वत्र यत्प्रतिज्ञातं मिथ्या तत्क्रियते कथम्। श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा, यो मां जयति सङ्ग्रामे यो मे दर्पं व्यपोहति, यो मे प्रतिबलो लोके स मे भर्ता भविष्यति। तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महासुरः, मां जित्वा किं चिरेणात्र पाणिं गृह्णातु मे लघु। दूत उवाच अवलिप्तासि मैवं त्वं देवि ब्रूहि ममाग्रतः। त्रैलोके कः पुमांस्तिष्ठेदग्रे शुम्भनिशुम्भयोः, अन्येषामपि दैत्यानां सर्वे देवान वैयुधि। तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्री त्वमेकिका। इन्द्राद्या सकला देवास्तस्थुर्येषां न संयुगे, शुम्भादीनां कथं तेषां स्त्री प्रयास्यसि सम्मुखम्। सा त्वं गच्छ मयैवोक्ता पार्श्वं शुम्भनिशुम्भयोः, केशाकर्षण निर्धूत गौरवामागमिष्यसि। देव्युवाच एवमेतद्बली शुम्भो निशुम्भश्चातिवीर्यवान्, किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा। सत्वं गच्छ मयोक्तं ते यदेतत् सर्वमादृतः, तदा चक्ष्वासुरेन्द्राय स च युक्तं करोतु यत्। इति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये देव्या दूत संवादो नाम पञ्चमोऽध्यायः अथ षष्ठोऽध्यायः ध्यानम्।
नागाधीश्वर विष्ठरां पणिपणोत्तम सोरुरत्नावलीं भास्वद्देहलतां दिवाकरनिभां नेत्रत्रयोद्भासितां मालाकुम्भकपालनीरजकरां चन्द्रार्धभूचूडां परां सर्वज्ञेश्वरभैरवाङ्कनिलयां पद्मावतीं चिन्तये। ऋषिरुवाच इत्याकर्ण्यवचो देव्याः स दूतोमर्षपूरितः समाचष्ट समागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यम् आकर्ण्यासुरराट् ततः सक्रोधः प्राह दैत्यानामधिपं धूम्रलोचनम् हे धूम्रलोचनाशुत्वं स्वसैन्यपरिवारितः आतामानय बलाद्दुष्टां केशाकर्षणविह्वलां तत्परित्राणदः कश्चिद्यदि वोत्तिष्ठते परः सहन्तव्यो मरो वापि यक्षो गन्धर्व एव वा। ऋषिरुवाच तेनाज्ञप्तस्ततः शीघ्रं स दैत्यो धूम्रलोचनः मृतषष्ट्या सहस्राणामसुराणां द्रुतं ययौ स दृष्ट्वा तां ततो देवीं तुहिनाचल संस्थितां जगादोच्चैः प्रयाहीति मूलं शुम्भनिशुम्भयोः न चेत्प्रीत्याद्य भवती मद्भर्तारमुपैष्यति ततो बलान्नयाम्येष केशाकर्षणविह्वला। देवी उवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेवं ततः किं ते करोम्यहम्। ऋषिरुवाच इत्युक्तः सोऽभ्यधावत्तामसुरो धूम्रलोचनः हुङ्कारेणैव तं भस्म सा चकाराम्बिका ततः अथ क्रुद्धं महासैन्यमसुराणां तथाम्बिकां ववर्ष सायकैस्तीक्ष्णैस्तथा शक्तिपरश्वदैः ततो धुतशटः कोपात् कृत्वा नादं सुभैरवम् पपातासुरसेनायां सिंहो देव्या स्ववाहनः कांश्चित्करप्रहारेण दैत्यानास्येन चापरान् आक्रान्त्या चाधरेणान्यान् सजगान महासुरान् केषांश्चित् पाठयामास नखैकोष्ठानि केशरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्नबाहुशिरसः कृतास्थेन तथा परे पपौ च रुधिरं कोष्ठादन्येषां धूतकेशरः क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केशरिणा देव्याश्चेन केशरिणा देव्या वाहनेनातिकोऽपि न श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनम् बलञ्चक्षयितं कृत्स्नं देवी केशरिणा ततः चुकोपदैत्याधिपतिः शुम्भप्रस्फुरिताधरः आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्डबलैर्बहुलैः परिवारितौ तत्र गच्छतं गत्वा च सा समानीयतां लघु केशेष्वाकृष्य बद्ध्वा वा यदि वशंशयो युधि तदाशेषायुधैः सर्वैरणि असुरैर्विनिहन्यतां तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामताम्बिकाम्। इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये शुम्भनिशुम्भसेनानी धूम्रलोचनवधो नाम षष्ठोऽध्यायः। अथ सप्तमोऽध्यायः ध्यानम् ध्यायेयं रत्नपीठे शुककलपटितं शृण्वतीं श्यामलाङ्गीं
न्यस्तैकाङ्घ्रिं सरोजे शशिशकलधरां वल्लकीं वादयन्तीं कल्हाराबद्धमालां नियमितविलसच्चूडिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासिभालां ऋषिर्वाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेतायुरभ्युद्यतायुधाः ददृशुस्ते ततो देवीमीषद्धासां व्यवस्थिताम् सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने ते दृष्ट्वा तां समादातुम् उद्यमञ्चक्रुरुद्यताः आकृष्टचापासिधरास्तथानि तत्समीपगाः ततः कोपञ्चकारोच्चैरम्बिका तानरीन् प्रति कोपेन चास्यावदनं वसीर्मरणमभूत्तदा भ्रुकुटीकुटिलात्तस्य ललाटफलकादृतम् कालीकरालवदना विनिष्क्रान्तासि पाशिनी विचित्रखट्वाङ्गधरा नरमाला विभूषणा द्वीपि चर्म परीधाना शुष्कमांसाति भैरवा अतिविस्तारवदना जिह्वा ललनभीषणा निमग्ना रक्तनयना नादापूरितनिङ्मुखा सावेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणाम भक्षयत तद्बलम् पार्ष्णिग्राहाङ्कुशग्राही योधघण्टा समान्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् तथैव योधं तुरगैरथं सारथिना सह निक्षिप्य वक्त्रे दशनैश्चर्वयत्यति भैरवम् एकं जग्राह केशेषु ग्रीवायामथ चापरम् पादेनाक्रम्य चैवान्यमुरसान्यमुपोथयत् तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथा सुरैः मुखेन जग्राहरुषा दशनैर्मतितान्यपि बलिनां तद्बलं सर्वमसुराणां तथात्मनाम् ममर्दा भक्षयच्चान्यानन्यांश्चाताडयत्तदा असिनानिहता केचित् केचित् कट्वाङ्गताडिताः जग्मुर्विनाशमसुरादन्ताग्राभिहतास्तथा क्षणेन तद्बलं सर्वमसुराणां निपातितम् दृष्ट्वा चण्डोऽभिदुद्रावतां कालीमतिभीषणाम् शरवर्षैर्महाभीमैर्भीमाक्षीं तां महासुरः छादयामासचक्रैश्च मुण्डक्षुक्तैः सहस्रशः तानि चक्राण्यनेकानि विषमानानि तन्मुखम् बभूर्यतार्कबिम्बानि सुबहूनि घनोदरम् ततो जहासातिरुषा भीमं भैरवनादिनी कालीकरालवक्त्रान्तर्दुर्दर्शदशनोज्ज्वला उत्थाय च महासिंहं देवी चण्डमधावत गृहीत्वा चास्य केशेषु शिरस्तेनासिनाच्छिनत् अथ मुण्डोऽप्यधावत्तां दृष्ट्वा चण्डं निपातितम् तमप्यपातयद्भूमौ सा खड्गाभिरतं वृषा हतशेषं ततः सैन्यं दृष्ट्वा चण्डं निपातितम् मुण्डं च सुमहावीर्यं दिशो दिशो भेजे भयातुरं शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टहासमिश्रमभ्येत्य चण्डिकाम् मया तवात्रोपरुतौ चण्डमुण्डौ महापशु युद्धयज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसि ऋषिरुवाच तावानीतौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच कालीं कल्याणी ललितं चण्डिकावचः यस्माच्चण्डं च मुण्डं च गृहीत्वा त्वमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यसि
इति श्री मार्कंडेय पुराणी सावण्णिके मन्वन्तरे देवी महात्म्ये चण्डमुण्डवधो नाम सप्तमोऽध्यायः। अथ अष्टमोऽध्यायः ध्यानम्। अरुणां करुणातरङ्गिताक्षीं हृतपाशाङ्कुशमुख्यचापहस्ताम् अणिमादिभिरावृतां मयूखैरहमित्येव विभावये भवानीम्। अथ अष्टमोऽध्यायः। ऋषिरुवाच, चण्डे च निहते दैत्ये, मुण्डे च विनिपातिते, बहुलेषु च सैन्येषु क्षयिते स्वसुरेश्वरः। ततः कोपपराधीनचेता शुम्भप्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः। अद्य सर्वबलैर्दैत्या षडशीतिरुधायुधाः, कम्बूनां चतुरशीतिर्निर्यान्तु स्वबलैर्वृताः। कोटिवीर्याणि पञ्चाशत् असुराणां कुलानि वै, शतं कुलानि धौम्राणां निर्गच्छन्तु ममाग्नया। कालकादौ हृदा मौर्या कालकेयास्तथा सुराः, युद्धाय सज्जा निर्यान्तु आग्नया त्वरिता मम। इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः, निर्जगाम महासैन्यसहस्रैर्बहुभिर्वृतः। आयातं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम्, ज्यास्वनैः पूरयामास धरणी गगनान्तरम्। ततः सिंहो महानादमतीवक्रतवान् नृप, घण्टास्वनेन तान्नादानम्बिका चोपब्रह्मयत्। धनुर्ज्या सिंहघण्टानां नादापूरितदिङ्मुखा, निनादैर्भीषणैः काली जिज्ञे विस्तारितानना। तन्निनादमुपसृत्य दैत्यसैन्यश्चतुर्दिशम्, देवी सिंहस्तथा काली सरोषैः परिवारिता। एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषाम्, भवायामरसिंहानामतिवीर्यबलान्विताः। ब्रह्मेश गुहविष्णूनां तथेन्द्रस्य च शक्तयः, शरीरेभ्यो विनिष्क्रम्य तद्रूपैस्तञ्चण्डिकां ययुः। यस्य देवस्य यद्रूपं यथाभूषणवाहनं, तद्वदेव हि तच्छक्तिरसुरान् योद्धुमाययौ। हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः, आयाता ब्रह्मणः शक्तिर्ब्रह्माणि साभिधीयते। माहेश्वरी वृषारूढा त्रिशूलवरधारिणी, महाहिवलया प्राप्ता चन्द्ररेखा विभूषणा, कौमारी शक्तिहस्ता च मयूरवरवाहना। योद्धुमभ्याययौ दैत्यानम्बिका गुहरूपिणी, तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता। शङ्खचक्रगदाशार्ङ्गखड्गहस्ताभ्युपाययौ, यज्ञवाराहमतुलं रूपं या विभ्रतो हरेः। शक्तिस्ताप्याययौ तत्र वाराहीं विभ्रतीतनुं, नारसिंही नृसिंहस्य विभ्रती सदृशं वपुः। प्राप्ता तत्र तटाक्षेपक्षिप्तनक्षत्रसम्मतिः, वज्रहस्ता तथैवैन्द्रीगजराजोपरिस्थिता। प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा, ततः परिवृतस्ताभिरीशानो देवशक्तिभिः। हन्यन्तामसुरा शीघ्रं मम प्रीत्याः चण्डिकाम्। ततो देवी शरीरात्तु विनिष्क्रान्तातिभीषणा, चण्डिका शक्तिरत्युग्रा शिवाशतनिनादिनी। सा चाह धूम्रजटिलमीशानमपराजिता, दूतत्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः। ब्रूहि शुम्भं निशुम्भं च दानवावति गर्वितौ, ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः। त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुजः, यूयं प्रयात पातालं यदि जीवितुमिच्छत।
बलावले पादतचेत् भवन्तो युद्धकांक्षिणः तदागच्छ तत्रप्यन्तो मच्छिवापिशिते नवः यतो नियुक्तो दौत्येन तया देव्या शिवस्वयम् शिवदूतीति लोकेऽस्मिन् स्ततः साख्यातिमागता तेऽपि श्रुत्वा वचो देव्याः शर्वाख्यातम् महासुराः अमर्षा पूरिता जग्मुर्यतः कात्यायनी स्थिता ततः प्रथममेवाग्रेशरशक्तृष्टिवृष्टिभिः हन्यन्तामसुराः वर्षरुद्धतामर्षास्ताम् देवीममरारयः सा च तान् प्रहितान् बाणाञ्चूलचक्रपरश्वथान् चिच्छेदलीलयाद्मात धनुर्मुक्तैर्महेषुभिः तस्याग्रतस्तता कालीशूलपातविदारितान् कट्वाङ्गप्रोतितांश्चारिन् कुर्वती व्यचरत्तदा कमण्डलू जलाक्षेप हतवीर्यान् हतौ जसः ब्रह्माणि चाकरोच्छत्रून् येन येन स्मधावती महेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्याञ्जघानकौमारी तथा शक्त्यातिकोपिना ऐन्द्रीकुलिशपातेन शतशो दैत्यदानवा पेतुर्विदारिता पृथ्व्यां रुधिरौघप्रवर्षिणः तुण्डप्रहारविध्वस्तादंष्ट्राग्रक्षतवक्षसः वराहमूर्त्यान्यपतंश्चक्रेण च विदारिताः नखैर्विदारितांश्चान्यान् भक्षयन्ती महासुरम् मानारसिंही च चाराजौ नादापूर्णदिगम्बरा चण्डाट्टहासैरसुरा शिवदूत्याभिदूषिताः पेतुः पृथिव्यां पतितांस्तांश्च कादात् सा तदा इति मातृगणं क्रुद्धं मर्दयन्तं महासुरम् दृष्ट्वाभ्युपायैर्विविधैर्नेषुर्देवारिसैनिकाः पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याययो क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यस्तत्प्रबाणस्तदासुरः युयुधे स गदापाणिरिन्द्रशक्त्या महासुरः ततश्चेन्द्रीस्ववज्रेण रक्तबीजमताडयत् कुलिशेणाहतस्याशु बहुशुश्रावशोणितम् समुत्तस्तुस्ततो योधास्तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमा ते चापि युयुधुस्तत्र पुरुषारक्तसम्भवाः समं मातृभिरत्युग्रशस्त्रपातातिभीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाह रक्तं पुरुषास्ततो जाता सहस्रशः वैष्णवी समरे चैनं चक्रेणाभिजगानः गदया ताडयामास इन्द्रीतमसुरेश्वरं वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जघानकौमारी द्वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् स चापि गदया दैत्यः सर्वा एवानहत् पृथक् मात्रीः कोपसमाविष्टो रक्तबीजो महासुरः तस्याहतस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयौ वै रक्तौघस्तेनासञ्चतसोऽसुराः तैश्चासुरासृक्सम्भूतैरसुरैः सकलं जगत् व्याप्तमासीत् ततो देवाभयमाजग्मुरुत्तमम् तान् विषण्णान् सुरान् दृष्ट्वा चण्डिकाप्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु मच्छस्त्रपातसम्भूतान् रक्तबिन्दून् महासुरान्
रक्तबिन्दोः प्रतीच्यत्वं वक्त्रेणानेन वेगिता भक्षयन्ति चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यक्षीण रक्तो गमिष्यति वक्ष्यमाणास्त्वया चोग्रान् चोत्पत्स्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजगानतम् मुखेन काली जगृहे रक्तबीजस्य शोणितम् ततो सा वाजगानात गदया तत्र चण्डिका न चास्या वेदनाञ्चक्रे गदा पातोल्पिकामपि तस्याः तस्य देहात्तु बहु शुश्रावशोणितम् यतस्ततस्तद्वक्त्रेण सां चामुण्डा सम्प्रतीच्छति मुखे समुद्गता ये स्या रक्तपातान् महासुरा तांश्चकादात चामुण्डा पपौ तस्य च शोणितम् देवी शूलेन वज्रेण बाणैर्रसिभिर्रष्टिभिः जघान रक्तबीजं तं चामुण्डापीतशोणितम् सपपातमही पृष्ठे शस्त्रसङ्गसमाहतः नीरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षम् अतुलम् अवापुस्त्रदशा नृप तेषाम् मातृगणो जातो ननर्ता श्रृङ्मदोद्धतः इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवि माहात्म्ये रक्तबीजो वदो नाम अष्टमोऽध्यायः। मातः समस्तजगतां परमस्य पुंसः शक्तिस्वरूपिणि शिवे करुणार्द्रचित्ते लोकस्य शोकशमनाय कृतावतारे श्रीसारदेस्तु शिवदे तव सुप्रभातम् बाल्ये भवस्य तमसः परिहारयित्रे लीला मनुष्यवपुषे तगदाधराय दत्ते तदर्पितदियाप्तसमस्तविद्ये श्रीसारदेस्तु शिवदे तव सुप्रभातम् बाल्यात्परे वयसि भर्तरि सम्प्रवृत्ताम् उन्मत्त इत्यनुचितामवधूय वार्ताम् तद्दर्शनक्रमितदुर्गमदूरमार्गे श्रीरामकृष्णदयिते तव सुप्रभातम् सन्न्यासितं पतिमवेक्ष्य च नोद्विजाने सेवार्पितत्रिकरणे परिशुद्धचित्ते तत्साधनाचरमसीं निसमर्पिताङ्घ्रे श्रीरामकृष्णदयिते तव सुप्रभातम् यामेव चात्मजननीं भवतारिणीं च सेवापरां तु बुबुधे गुरुरस्तभेदः तस्याः समस्तजगतोऽस्य शरण्यमूर्ते श्रीरामकृष्णदयिते तव सुप्रभातम् आवृण्वती परमिकां प्रकृतिं स्वकीयां संसारिणीव बहुदुःखजले भवाब्धौ सर्वं सहे श्रितजनोद्धरणैकदीक्षे श्रीरामकृष्णदयिते तव सुप्रभातम् गेहस्य मार्जनविधौ मम कर्म शान्ति नायात्यसङ्ख्यभुज निष्क्रियमाणमेवम् आकस्मिकोक्तिविवृताखिल शक्तिरूपे श्रीरामकृष्णदयिते तव सुप्रभातम् श्रीरामकृष्णदयिते तदभीनतत्त्वे तद्भक्तवृन्दपरिपालिनि मुक्तिदात्री तद्भावरक्तहृदये तदभिन्नतत्त्वे मातः समस्तजगतां तव सुप्रभातम् श्रीरामकृष्णदयिते तव सुप्रभातम् ॐ असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मामृतं गमय ॐ शान्तिश्शान्तिश्शान्तिः ॐ सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिश्शान्तिश्शान्तिः।
ओम शन्नो मित्रश्यं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि तत् सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ओम शांति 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 ही ओम भद्रं कर्णेभिःशृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम शांति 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 ही ओम तच्छयोरावृणीमहे गातुं यज्ञाय गातु यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊध्वंजि गातु भेषजं शन्नो अस्तु द्विपदे शं चतुष्पदे ओम शांति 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 ही ओम मधुवातारतायते मधुक्षरन्ति सिंधवः माध्वीर्नसंतोषधीः मधुनक्तमुतोषसी मधुमत्पार्थिवगं रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागम् अस्तु सूर्यः माध्वीर्गावो भवन्तु नः ओम मधु ओम मधु ओम मधु ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ओम शांति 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 ओम द्यौः शान्तिरन्तरिक्षं शांति पृथिवी शान्तिरापः शान्तिरोषधयः शांति वनस्पतयः शान्तिर्विश्वे देवाः शांति ब्रह्म शांति सर्वं शांति शांतिरेव शांति सामा शांतिरेधि ओम शांति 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 ओम भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओम भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ओम नमः शिवाय ओम ह्रीं रामकृष्णहंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् ओम ह्रीं रामकृष्णहंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् ओम ह्रीं रामकृष्णहंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् ओम वाग्देव्यै च विद्महे विरिञ्चि पत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् ओम वाग्देव्यै च विद्महे विरिञ्चि पत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् ओम वाग्देव्यै च विद्महे विरिञ्चि पत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् ओम महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ओम महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि
तन्नो लक्ष्मी प्रचोदयात्। ओम महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां षड्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्ड शुम्भासुरप्रमुखदैत्यविनाशदक्षां ब्रह्मेन्द्ररुद्रमुनिमोहनशीललीलां चण्डीं समस्तसुरमूर्तिमनेकरूपां। प्रातर्भजामि भजतामभिलाषदात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धनविमोचनहेतुभूतां मायां परां समधिगम्य परस्य विष्णोः मायां परां समधिगम्य परस्य विष्णोः। ॐ भद्रकाल्यै नमो नित्यं सरस्वत्यै नमो नमः। वेदवेदाङ्गवेदान्त विद्यास्थानेभ्य एव च जय जय देवी चराचरसारे कुचयुगशोभितमुक्ताहारे वीणापुस्तकराजितहस्ते भगवति भारति देवि नमस्ते। विश्वरूपस्य भार्यासि पद्मे पद्मालये शुभे सर्वतः पाहि मां देवी महालक्ष्मी नमोस्तुते। अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे ज्ञान वैराग्य सिद्ध्यर्थं भिक्षां देहि मे पार्वती माता मे पार्वती देवी पिता देवो महेश्वरः बांधवा शिव भक्ताश्च स्वदेशो भुवनत्रयम् बांधवा शिव भक्ताश्च स्वदेशो भुवनत्रयम्। सर्वेभ्यो देवेभ्यो नमः सर्वाभ्यो देवीभ्यो नमः नमः परमऋषिभ्यो नमः परमऋषिभ्यः। हरि ओम तत्सत् श्रीरामकृष्णार्पणमस्तु। जय श्री श्री चंडी माई की जय। जय श्री श्री दुर्गा माई की जय। जय श्री गुरु महाराज जी की जय। जय महामाई की जय। जय स्वामी जी महाराज जी की जय। जय भगवान बुद्ध देव की जय। जय भगवान यीशु कृष्ण देव की। ॐ यत्कटाक्ष समुपासना विधि सेवकस्य सकलार्थ संपदः संतनोति वचनांगमानसैस्त्वां मुरारिहृदयेश्वरीं भजे। अरुणकमल संस्थात द्रजपुञ्जवर्णाकर कमलदृतेष्टा भीतियुग्माम्बुजा च मणिकटक विचित्रालंकृता कल्पजालैस्सकलभुवन माता संततं श्रीश्रियै नः। वंदे लक्ष्मीं परशुमयीं शुद्धजाम्बूनदाभां तेजोरूपां कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं ददानामाद्यां शक्तिं सकलजननी विष्णुवामाङ्कसंस्थां या श्रीपद्मवने कदम्बशिखरे राजगृहे कुञ्जरे श्वेते चाश्वयुते वृषे च युगले यज्ञे च युपस्थिते शङ्खे देवकुले नरेन्द्रभवने गङ्गातटे गोकुले या श्रीस्तिष्ठति सर्वदा मम गृहे भूयात् सा निश्चला। या सा पद्मासनस्थारर्भलकृतिः पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनभरणमिता शुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैस्नापिता हेमकुम्भैर्नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता। अङ्गं मरे पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृता किल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया। मुग्धा मुहुर्विदधती वदने मुरारे प्रेमत्रपा प्रणीतानि गता गतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया। विश्वामरेन्द्रपदविभ्रमदानदक्षमानन्दहेतुरधिकं मुरविद्भिषोऽपि
ईशन्निषीदतु मयि क्षणमिक्षणार्धमिन्दीवरोदर सहोदरमिन्दिराय आमीलताक्षमधिगम्य मुदा मुकुन्दमानन्दकन्दमणिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयनाङ्गनाय बाह्वन्तरे मधुचितश्रतकौस्तुभेयाहारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाय कालाम्बुदालिलतोरसिकैटभारेर्धाराधरे स्फुरति यातडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनाय प्राप्तं पदं प्रथमतः किल यत्प्रभावान्माङ्गल्यभाजिमधुमातिनिमन्मतेन मय्या प्रदेतदिहमन्तरमिक्षणार्थं मन्दालसञ्चमकरालयकन्यकाय दद्याद्दयानुपवनो द्रविणाम्बुधा रामस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्मधर्ममपनैचिराय दूरं नारायणप्रणयिनी नयनाम्बुवाः इष्टाभिशिष्टमतियोऽपि यया दयार्द्रदृष्टा त्रिविष्टपपदं सुलभं लभन्ते दृष्टिप्ररिष्टकमलोदरदीप्तिरिष्टां पुष्टिं प्रशिष्ट मम पुष्करविष्टराय गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्बरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेरुसंस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणाण्डवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षी त्वद्वन्दनानि तुरतारुणोद्यतानि मामेव मातरिंशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिस्सेवकस्य सकलार्थसम्पदः सन्तनोऽधिवचनाङ्गमानसैस्त्वां मुरारिहृदयेश्वरीं भजे सरस्वतीनिलये सर्वोजहस्ते धवलतमां शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरिप्रसीद मह्यम् दिग्हस्तिभिक्कनककुम्भमुखावसृष्टस्वर्वाहिनी विमलचारजलापृताङ्गीं प्रातर्नमामि जगतां जननीम् अशेषलोकाब्धिनाथ गृहिणीम् अमृताब्धिपुत्रीम् कमले कमलाक्षवल्लभित्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय माम किञ्चनानां प्रथमं पात्रमकृत्रिमं दयाया स्तुवन्ति ये स्तुतिभिरभूमिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभाजिनो भवन्ति ते भुवि बुधभाविताशया सुवर्णधारास्तोत्रं मे शङ्कराचार्यनिमित्तं सन्निधिं मे पटे नित्यं सुखभेदसमो भवेत् मङ्गलो भूमिपुत्रश्चरणहर्ताधनप्रदः स्थिरासनो महाकाय सर्वकर्मावरोधकः लोहितो लोहिताङ्गश्च सामगानां कृपाकरः आधरात्मजक्कुजो भौमो भूतिदो भूमिनन्दन अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टे कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं मे श्रद्धया पठे तृणं न जायते तस्य दिनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्यैतत्पठनीयं सदा नृपीन तेषां मम जापीडा स्वल्पापि भवति क्वचित् अङ्गारक महाभान भगवन्भक्तवत्सल त्वां नमामि ममाशेषं ऋणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्यवहा भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रतुराराध्य भोगमुक्ताचितात्मनः तुष्टो ददासि साम्राज्यं दुष्टो हरिचर्चात् गिरिञ्चक्रविष्णूनां मनुष्याणां तु काकता तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल त्वांस्मि शरणं गतार्ण दारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशाभि श्लोकैर्यस्तौ तितरास्तं महतीं श्रीमाप्नोति ह्यपरोदनदो युवा।